दिनकरवदनं तीक्ष्णदंष्ट्राकराळं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिभद्रं रं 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 राजयोगं सकलशुभनिधिं सप्तवेगाळवेद्यं रं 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 राक्षसान्तम् सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तम् विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धियोगम् रथजनसदयम् आर्यपूजाचिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं सं साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् विकटमुखं सूक्ष्म सूक्ष्मावतारं हं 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 अन्तरात्मं रविशसि नयनं रम्य गम्भीरवीवं हं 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 अट्टहासम्